क्षालयेत् बाह्यम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभयकरं शान्तम् स्मरेत्तन्नामपूर्वकम् प्रसन्नवदनां भोजम् सर्वदेवस्वरूपिणम् तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि तया संक्षालयेत् बाह्यम् आन्तरं दैहिकं बलम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभयकरं शान्तम् स्मरेत्तन्नामपूर्वकम् प्रसन्नवदनां भोजम् सर्वदेवस्वरूपिणम् तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि तया संक्षालयेत् बाह्यम् आन्तरं दैहिकं मलम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं पराभयकरं शान्तम् स्मरेत्तन्नामपूर्वकम् प्रसन्नवदनां भोजम् सर्वदेवस्वरूपिणम् तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि तया संक्षालयेत् बाह्यम् आन्तरं दैहिकं मलम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभयकरं शान्तम् स्मरेत्तन्नामपूर्वकम् प्रसन्नवदनां भोजम् सर्वदेवस्वरूपिणम् तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि तया संक्षालयेत् बाह्यम् आन्तरं दैहिकं मलम् तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। तीर्थानि दक्षिणे पादे वेदास्तन्मुखमाश्रिताः पीयूषभाजनं हंहो सद्गुरोः करनेत्रयोः। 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 आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः। आपादमौलिपर्यन्तं
गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः सिद्ध्यन्ति च मनोरथाः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः तस्मै श्री गुरवे नमः दत्तात्रेय समारंभां नृसिंहादिकमध्यमां सच्चिदानन्दपर्यन्तां वन्दे गुरुपरम्परां हंसाभ्यां परिवृत्तः अर्धकमले शुद्धे जगत्कारणं विश्वाकारमनेकदेहनिलयं स्वच्छन्दमा